श्रीप्रदोषस्तोत्राष्टकम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके। कैलाससेव भुवने त्रिजगन्निनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे। नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा। भगवती गेय प्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपयुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसां गणश्च। ये नेत्रैलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने ज्यमाने सर्वे प्रसीदन्ति सुरा धीनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिग्रहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि। तद्दोषपरिहारार्थं शरणं यातु शंकरम्। श्रीस्कंद पुराणांतर्गत प्रदोषस्तोत्राष्टकम्। श्री प्रदोषस्तोत्राष्टकम् सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि। संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे
येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलाससेव भुवने त्रिजगनिनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपयुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुरा धीनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि तद्दोषपरिहारार्थं शरणं यातु शंकरम्। श्री स्कंद पुराणांतर्गत प्रदोष स्तोत्राष्टकम्। श्री प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र
सौभाग्यसम्पदधिकास्तैहेव लोके कैलाससेव भुवने त्रिजगनिनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे। वाग्देवी धृतवल्लकी शतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेय प्रयोगान्विता। विष्णुः सान्द्र मृदङ्गवादनपयुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम्। गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः। अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः। तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुरा धीनाथाः। एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः। अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि तद्दोषपरिहारार्थं शरणं यातु शंकरम्। श्री स्कंद पुराणांतर्गत प्रदोष स्तोत्राष्टकम्। श्री प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्हृदयं ब्रवीमि। संसारमुल्बण मसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा। येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये। एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः। ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसां घ्रिसरोजपूजाम्। नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलाससेव भुवने त्रिजगनिनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे।
वाग्देवी धृतवल्लकी सतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपयुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व विद्याधरां रवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने जमाने सर्वे प्रसीदन्ति सुरा धीनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि तद्दोषपरिहारार्थं शरणं यातु शंकरम्। श्री स्कंद पुराणांतर्गत प्रदोष स्तोत्राष्टकम्। श्री प्रदोष स्तोत्राष्टकम्। सत्यं ब्रवीमि परलोकहितं ब्रवीम सारं ब्रवीम्युपनिषद्धृदयं ब्रवीमि संसारमुल्बणमसारमवाप्यजन्तोः सारोऽयमीश्वरपदाम्बुरुहस्य सेवा येनार्चयन्ति गिरिशं समये प्रदोषे येनाचितं शिवमपि प्रणमन्ति चान्ये एतत्कथां श्रुतिपुटैर्न पिबन्ति मूढास्ते जन्म जन्मसु भवन्ति नरा दरिद्राः ये वै प्रदोषसमये परमेश्वरस्य कुर्वन्त्यनन्यमनसाङ्घ्रिसरोजपूजाम् नित्यं प्रवृद्धधनधान्यकलत्रपुत्र सौभाग्यसम्पदधिकास्तैहेव लोके कैलाससेव भुवने त्रिजगनिनेत्रीं गौरीं निवेश्य कनकाचितरत्नपीठे नृत्यं विधातुमभिवाञ्छति शूलपाणौ देवाः प्रदोषसमये नु भजन्ति सर्वे वाग्देवी धृतवल्लकी सतमखो वेणुं दधत्पद्मजस्तालो निद्रकरो रमा भगवती गेय प्रयोगान्विता विष्णुः सान्द्र मृदङ्गवादनपयुर्देवाः समन्तात् स्थिताः सेवन्ते तमनुप्रदोषसमये देवं मृडानीपातम् गन्धर्वयक्षपतगोरगसिद्धसाध्व
विद्याधरां रवराप्सरसां गणश्च ये नेत्रिलोकनिकलयाः सहभूतवर्गाः प्राप्ते प्रदोषसमये हरपार्श्वसंस्थाः अतः प्रदोषे शिव एक एव पूज्योऽथ नान्ये हरिपद्मजाद्याः तस्मिन् महेशे विधिने यजमाने सर्वे प्रसीदन्ति सुरा धीनाथाः एष ते तनयः पूर्वजन्मनि ब्राह्मणोत्तमः प्रतिगृहैर्वयो निन्ये न दानाद्यैः सुकर्मभिः अतो दारिद्र्यमापन्नः पुत्रस्ते द्विजभामिनि तद्दोषपरिहारार्थं शरणं यातु शङ्करम्। श्रीस्कन्दपुराणान्तर्गत प्रदोषस्तोत्राष्टकम्।